अथ 10मोऽध्यायः। श्रीशुक उवाच अत्र सर्गो विसर्गश्च स्थानं पोषणमूतयः मन्वन्तरेशानुकथा निरोधो मुक्तिराश्रयः। अत्र सर्गो विसर्गश्च स्थानं पोषणम् ऊतयः मन्वन्तरेशानुकथा निरोधो मुक्तिराश्रयः। दशमस्य विशुद्ध्यर्थम् नवानामिह लक्षणम् वर्णयन्ति महात्मानः श्रुतेनार्तेन चाञ्जसा भूतमात्रेन्द्रियधियाम् जन्मसर्ग उदाहृतः। ब्रह्मणो गुणवैषम्यात् विसर्गः पौरुषस्मृतः स्थितिर्वैकुण्ठविजयः पोषणम् तदनुग्रहः मन्वन्तराणि सद्धर्म ऊतयः कर्मवासनाः अवतारानुचरितम् हरेश्चास्यानुवर्तिनाम् सताम् ईशकथाः प्रोक्ताः नानाख्यानोपबृंहिताः। निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपम् स्वरूपेण व्यवस्थितिः। आभासश्च निरोधश्च यतश्चाध्यवसीयते साश्रयः परम् ब्रह्म परमात्मेति शब्द्यते। योऽध्यात्मिकोऽयम् पुरुषः सोऽसौ एवादिदैविकः यस्तत्रोभयविच्छेदः पुरुषो ह्याधिभौतिकः। एकम् एकतराभावे यदा नोपलभामहे त्रितयम् तत्रयो वेद स आत्मा स्वाश्रयाश्रयः। पुरुषोऽण्डम् विनिर्भिद्य यदासौ स विनिर्गतः आत्मनोऽयनम् अन्विच्छन् अपोस्राक्षीत् शुचिः शुचिः तास्ववात्सीत् स्वसृष्टासु सहस्रपरिवत्सरान्। तेन नारायणो नाम यदापः पुरुषोद्भवाः द्रव्यम् कर्म च कालश्च स्वभावो जीव एव च यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया। एको नानात्वम् अन्विच्छन् योगतल्पात् समुत्थितः वीर्यम् हिरण्मयम् देवो मायया व्यसृजत्रिधा अधिदैवम् अथाध्यात्मम् अधिभूतम् इति प्रभुः। यतैकम् पौरुषम् वीर्यम् त्रिधा विद्यत तच्छृणु। अन्तःशरीराकाशात् पुरुषस्य विचेष्टतः ओजः सहो बलम् जज्ञे ततः प्राणो महान्नसुः। अनुप्राणन्ति यम् प्राणाः प्राणन्तम् सर्वजन्तुषु अपानन्तम् अपानन्ति नरदेवमिवानुगाः। प्राणेन क्षिपता क्षुत्रिड् अन्तरा जायते प्रभोः पिपासतो जक्षतश्च प्राङ्मुखम् निरभिद्यत मुखतस्तालुनिर्भिन्नम् जिह्वा तत्रोपजायते ततो नानारसो जज्ञे जिह्वया योऽधिगम्यते। विवक्षोः मुखतो भूम्नो वह्निर्वाग्व्याहृतम् तयोः जले वै तस्य सुचिरम् निरोधः समजायत। नासिके निरभिद्येताम् दोधूयति नभस्वती तत्र वायुर्गन्धवहो घ्राणो नसि जिगृक्षतः। यदात्मनि निरालोकम् आत्मानम् च दिदृक्षतः निर्भिन्ने ह्यक्षिणी तस्य ज्योतिश्चक्षुर्गुणग्रहः बोध्यमानस्य ऋषिभिः आत्मनः तज्जिगृक्षतः। कर्णौ च निरभिद्येताम् दिशः श्रोत्रम् गुणग्रहः वस्तुनो मृदुकाठिन्य लघुगुर्वोष्णशीतताम् जिगृक्षतः त्वम् निर्भिन्ना तस्याम् रोममहीरुहाः तत्र चान्तर्बहिर्वातः त्वचालब्धगुणोऽवृतः। हस्तौ रुरुहतुस्तस्य नानाकर्मचिकीर्षया
तयोस्तु बलमिन्द्रश्च आदानम् उभयाश्रयम् गतिम् जिगीषतः पादौ रुरुहादेऽभिकामिकाम् पद्भ्याम् यज्ञः स्वयम् हव्यम् कर्मभिः क्रियते नृभिः निरभिद्यतसिष्णो वै प्रजानन्दामृतार्तिनः उपस्थ आसीत् कामानाम् प्रियम् तदुभयाश्रयम् उत्सिसृक्षोः धातुमलम् निरभिद्यत वैकुदम् ततः पायुस्ततो मित्र उत्सर्ग उभयाश्रयः आसिसृप्सोः पुरः पुर्या नाभिद्वारमपानतः तत्रापानस्ततो मृत्युः पृथक्त्वम् उभयाश्रयम् आदित्सोरन्नपानानाम् आसन् कुक्ष्यन्त्रनाडयः नद्यः समुद्राश्च तयोः तुष्टिः पुष्टिस्तदाश्रये निदिध्यासोरात्ममायाम् हृदयम् निरभिद्यत ततो मनस्ततश्चन्द्रः सङ्कल्पः काम एव च त्वक्चर्म मांसरुधिर मेदो मज्जास्ति धातवः भूम्यप्तेजोमयाः सप्त प्राणो व्योमाम्बुवायुभिः गुणात्मकानीन्द्रियाणि भूतादिप्रभवा गुणाः मनः सर्वविकारात्मा बुद्धिः विज्ञानरूपिणी एतद्भगवतो रूपम् स्थूलम् ते व्याहृतम् मया मह्यादिभिश्चावरणैः अष्टभिः बहिरावृतम् अतः परम् सूक्ष्मतमम् अव्यक्तम् निर्विशेषणम् अनादिमध्यनिधनम् नित्यम् वाङ्मनसः परम् अमुनी भगवद्रूपे मया ते अनुवर्णिते उभे अपि न गृह्णन्ति माया सृष्टे विपश्चितः स वाच्यवाचकतया भगवान् ब्रह्मरूपधृक् नामरूपक्रियाधत्ते स कर्मा कर्मकः परः प्रजापतीन् मनून् देवान् ऋषीन् पितृगणान् पृथक् सिद्धचारणगन्धर्वान् विद्याध्रासुरगुह्यकान् किन्नराप्सरसो नागान् सर्पान् किम् पुरुषोरगान् मातृरक्षः पिशाचांश्च प्रेतभूतविनायकान् कूष्माण्डोन्मादवेतालान् यातुधानान् ग्रहानपि खगान् मृगान् पशून् वृक्षान् गिरीन् नृपसरीसृपान् द्विविधाश्चतुर्विधा येऽन्ये जलस्थलनभौकसः कुशला कर्मणाम् गतयस्त्विमाः सत्त्वम् रजस्तम इति तिस्रः सुरनृनारकाः तत्राप्यैकैकशो राजन् भिद्यन्ते गतयस्त्रिधा यदैकैकतरोऽन्याभ्याम् स्वभाव उपहन्यते स एवेदम् जगद्धाता भगवान् धर्मरूपधृक् पुष्णाति स्थापयन् विश्वम् तिर्यम् नरसुरात्मभिः ततः कालाग्निरुद्रात्मा यत्सृष्टम् इदमात्मनः सन्नियच्छति कालेन घनानीकमिवानिलः इत्थम् भावेन कथितो भगवान् भगवत्तमः नेत्तम् भावेन हि परम् द्रष्टुमर्हन्ति सूरयः नास्य कर्मणि जन्मादौ परस्यानुविधीयते कर्तृत्वप्रतिषेधार्थम् माययारोपितम् हि तत् अयम् तु ब्रह्मणः कल्पः सविकल्प उदाहृतः विधिः साधारणो यत्र सर्गाः प्राकृतवैकृताः परिमाणम् च कालस्य कल्पलक्षणविग्रहम् यथा पुरस्ताद्व्याख्यास्ये पाद्मम् कल्पम् अथो शृणु शौनक उवाच यदाहनो भवान् सूत क्षत्रा भागवतोत्तमः चचार तीर्थानि भुवः त्यक्त्वा बन्धून् सुदुस्त्यजान्
कुत्र कौशारवेस्तस्य संवादोऽध्यात्मसंश्रितः यद्वा स भगवांस्तस्मै पृष्टः तत्त्वम् उवाचः ब्रूहि नस्तदिदम् सौम्य विदुरस्य विचेष्टितम् बन्धुत्यागनिमित्तम् च तथैवागतवान् पुनः सूत उवाच राज्ञा परीक्षिता पृष्टो यदवोचन्महामुनिः तद्वोभिदास्ते शृणुत राज्ञः प्रश्नानुसारतः इति श्रीमद्भागवते महापुराणे वैयासिक्याम् 18 पारमहंस्याम् संहितायाम् 2. दशमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणम् गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।